रक्षतु ऋषोवाय ॐ रक्षतु शूलधर्तु चलने रक्षतु नीलकण्ठो हिमवति रक्षतु शङ्करः सर्वत्र सर्वकाले च सर्वावस्थासु शङ्करः वातेन रक्षतु व्याघ्रेशः सोमेन रक्षतु चन्द्रमौलिः ग्रहपीडां विनाशयतु विश्वेशो मां सदाशिवः अन्धकासुरसंहारं यः कृत्वा रक्षति प्रजाः स एव मां सदा रक्षेत् दक्षिणामूर्तिरव्ययः शिवः शर्वो हरशम्भु पशुपतिर्पिनाकधत्त मां रक्षतु जगन्नाथो भूतेशो भक्तवत्सलः नमः शूलाय च चापाय खड्गाय च वानिने भस्मिने भस्मरूपाय लिंगाय परमात्मने नमः कैलासवासाय श्मशानप्रियधारिणे कदम्बवनवासाय मम शत्रुनिवारणम् गजासुरमखस्रष्टुं दग्ध्वा रक्षतु मे हरः त्रिपुरारिर्महादेव सर्वरोगनिवारणः शिवरक्षास्तोत्रमिदं प्रातरुत्थाय यः पठेत् सर्वभूतभयाद्भीतो लभते परमं सुखम् शिवेन रक्षितो यस्य मनः कायः सदा निरराम् तस्य त्रैलोक्यनाथोऽपि कर्तुं न क्षमते भयम् इति श्रीस्कन्दपुराणे कैलासखण्डे विष्णुप्रोक्तं श्रीशिवरक्षास्तोत्रं सम्पूर्णम्।